श्रीमद् वाल्मीकि रामायणं अयोध्याकाण्डं प्रथमः सर्गः। भरते शत्रुघ्नेन सह मातुलगृहं गते अनेकाभि रामगुणैर् आवर्जितो दशरथो रामं युवराजं मेने यौवराज्याभिषेकसिद्धये च कैकेयराजं विनानेक नृपपुङ्गवान् आनाय्य तैः समं सदः प्रविवेश। गच्छता मातुलकुलं भरतेन तदा नगः शत्रुघ्नो नित्यशत्रुघ्नो नीतः प्रीतिपुरस्कृतः। स तत्र न्यवसद्भ्रात्रा सह सत्कार सत्कृतः अश्वपतिना पुत्रस्नेहेन लालितः। तत्रापि निवसन्तौ तौ तप्यमानौ च कामतः। भ्रातरौ स्मरतां वीरौ वृद्धं दशरथं नृपं राजा पितौ महातेजा सस्मार प्रोषितौ सुतौ उभौ भरतशत्रुघ्नौ महेन्द्रवरुणोपमौ। सर्वयेव तु तस्येष्टाश्चत्वारः पुरुषसभाः स्वशरीराद्विनिर्वृद्धाश्चत्वार इव बाहवः। तेषामपि महातेजा रामो रतिकरः पितुः स्वयम्भूरिव भूतानां बभूव गुणवत्तरः। स हि देवैरुदीर्णस्य रावणस्य वधार्तिभिः अर्तितो मानुषे लोके यज्ञे विष्णुसनातनः। कौसल्या शुशुभे तेन पुत्रेणामिते अमित तेजसा यथा वरेण देवानामदितिर्वज्रपाणिना। स हि रूपोपपन्नश्च वीर्यवाननसूयकः भूमावनुप अनुपम सूनुर्गुणैर्दशरथोपमः। स च नित्यं प्रशान्तात्मा मृदुपूर्वं च भाषते उच्यमानोऽपि परुषं नोतरं प्रतिपद्यते। कदाचित् उपकारेण कृतेर्नैकेन तुष्यति न स्मर तपकाराणां शतमप्यात्मवत्तया। शीलवृद्धैर्ज्ञानवृद्धैर्वयोवृद्धैश्च सज्जनैः कथयन्नास्तवै नित्यम् अस्त्रयोग्यान्तरेष्वपि। बुद्धिमान् मधुराभाषी पूर्वभाषी प्रियं वदः वीर्यवान्न च वीर्येण महता स्वेन विस्मितः। न चानृतकथो विद्वान् वृद्धान्तं प्रतिपूजकः। अनुरक्तः प्रजाभिश्च प्रजाश्चाप्यनुरज्यते। सानुक्रोशोजितक्रोधो ब्राह्मणः प्रतिपूजकः। दीनानुकम्पी धर्मज्ञो नित्यं प्रहर वाञ्छुचुः। कुलोचितमतिः क्षात्रं स्वधर्मं बहु मन्यते। मन्यते परया प्रीत्या महत्स्वर्गफलं ततः। नाश्रेयसि रतो यश्च न विरुद्धकथारुचिः। उत्तरोत्तरयुक्तीनां वक्ता वाचस्पतिर्यथा। अरोगस्तरुणो वाग्मी वपुष्मान् देशकालवित्। लोके परुषसारज्ञः साधुरेको विनिर्मितः। स तु श्रेष्ठैर्गुणैर्युक्तः प्रजानां पार्थिवात्मजः। बहिश्चर इव प्राणो बभूव गुणतः प्रियः। सर्वविद्याव्रतस्त्रातो यथावत् साङ्गवेदवित्। इश्वस्त्रो च पितुश्रेष्ठो बभूव भरताग्रजः। कल्याणाभिजनः साधुरदीनः सत्यवाग्गृजः।
सत्यवाग्रजुः कल्याणाभिजनसाधुरदीनः सत्यवाग्रजुः वृद्धैरभि विनीतश्च द्विजैर्धर्मार्थदर्शिभिः धर्मकामार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् लौकिके समयाचारे कृतकल्पो विशारदः निभृतः संवृताकारो गुप्तमन्त्र सहायवान् अमोघक्रोधहर्षश्च त्यागसंयमकालवित् दृढभक्तिस्थिरप्रज्ञो नासद्ग्राहीन दुर्विवचः निस्तन्द्रीर अप्रमत्तश्च स्वदोषपरदोषवित् शास्त्रज्ञश्च कृतज्ञश्च पुरुषान्तर कोविदः प्रग्रहानुग्रहयो यथा न्यायं विचक्षणः सत्सङ्ग्रह ग्रहानुग्रहणे स्थानविन्नग्रहस्य च आयकर्मण्युपायज्ञः सन्दृष्ट्यय कर्मवित् श्रैष्ठ्यं शास्त्रसमूहेषु प्राप्तो व्यामिश्रकेषु च अर्थधर्मौ च सङ्गृह्य मुखतन्त्रो च नश्चालसः अर्थधर्मौ च सङ्गृह्य मुखतन्त्रो न चालसः वैहारिकानां शिल्पानां विज्ञातार्थ विभागवित् आरोहे विनये चैव युक्तो वारणवाजिनाम् आरोहे विनये चैव युक्तो वारणवाजिनाम् धनुर्वेदविदां श्रेष्ठो लोकेतिर अतिरथ सम्मतः अभियाता प्रहर्ता च सेनानय विशारदः अप्रदृश्यश्च संग्रामे क्रुद्धैरपि सुरासुरैः अनसूयोजित क्रोधो न दृप्तो न च मत्सरी नावज्ञेयश्च भूतानां न च कालवशानुगः एवं श्रेष्ठैर्गुणैर्युक्तः प्रजानां पार्थिवात्मजः सम्मतस्त्रिषु लोकेषु वसुधाया क्षमा गुणैः बुद्ध्या बृहस्पतेस्तुल्यो वीर्ये चापि शचीपते तथा सर्वप्रजाकान्तैः प्रीतिसञ्जननैः पितुः गुणैर्विरुचे रामो दीप्तः सूर्ये इवांशुभिः तमेवं वृत्तसम्पन्नम् अप्रदृश्य पराक्रमम् लोकनाथोपमं नाथम् अकामयत मेदिनी एतैस्तु बहुभिर्युक्तं गुणैरनुपमैः सुतं दृष्ट्वा दशरथो राजा चक्रे चिन्तां परन्तपः अथ राज्ञो बभूवैव वृद्धस्य चिरजीविनः प्रीतिरेषा कथं रामो राजा स्यान्मयि जीवति एषा हस्य परा प्रीतिर्हृदि सम्परिवर्तते कदा नाम सुतं द्रक्ष्या अभिषिक्तमहं प्रियं वृद्धि कामो हि लोकस्य सर्वभूतानुकम्पकः मत्तः प्रियतरो लोके पर्जन्य इव वृष्टिमान् यमशक्रसमो वीर्ये बृहस्पतिसमो मतौ महीधरसमो धृत्या मत्तश्च गुणवत्तरः महीमहमिमां कृत्स्नाम् अधितिष्ठन्तमात्मजम् अनेन वयसा दृष्ट्वा यथा स्वर्गमवाप्नुयाम् इत्येवं विविधैस्तैस्तैरन्यपार्थिव दुर्लभैः
शिष्टैरपरिमयैश्च लोके लोकोत्तमैर्गुणैः तन्समीक्ष्य तदा राजा युक्तं समुदितैर्गुणैः निश्चित्य सचिवैः सार्धं यौवराज्यमन्यत दिव्यन्तरिक्षे भूमौ च घोरमुत्पातजं भयम् संचक्षे तमेधावी शरीरे चात्मनो जरा पूर्णचन्द्राननस्याथ शोकापनुदमात्मनः लोके रामस्य बुबुधे संप्रियत्वं महात्मनः आत्मनश्च प्रजानां च श्रेयसे च प्रियेण च प्राप्ते काले स धर्मात्मा भक्त्या त्वरितवान् नृपः नानानगरवास्तव्यान् पृथग्जानपदानपि समानिनाय मेदिन्यां प्रधानान् पृथिवीपतिः तान् भेष्म नानाभरणैर्यथार्हं प्रतिपूजितान् ददर्शालङ्कृतो राजा प्रजापतिरिव प्रजाः न तु केकय राजानं जनकं वा नराधिपः त्वरया चानयामास पश्चात्तौ श्रेष्यतः प्रियम् अथोपविष्टे नृपतौ तस्मिन् परपुरार्दने ततः प्रविविशुशेषा राजानो लोकसम्मताः अथ राजवितीर्णेषु विविधेष्वासनेषु च राजानमेवाभिमुखा निषेधुर्नियता नृपाः सलब्धमानैर्विनयान्वितैर्नृपैः पुरालयैर्जानपदैश्च मानवैः उपोपविष्टैर्नृपतिर् वृतो भभौ सहस्रचक्षुर्भगवानिवामरैः इत्याश्रे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे प्रथमः सर्गः।